वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे इदमस्ति पञ्चमं सत्रम्। एतद्विषये भवताम् एकेपि प्रश्नाः सन्ति चेत् तगसिंहराजपुरोहितमहोदयं प्रष्टुमर्हन्ति इति सूचना दत्ता आसीत्। बहवः प्रश्नान् प्रेषितवन्तः, उत्तरमपि प्राप्तवन्तः इति अहं चिन्तयामि। तथापि मया एव यदि कुत्रापि उत्तरं वक्तव्यं भवति तस्य उत्तरं केवलम् अहं वदामि। तथा एकः प्रश्नः तत्र आसीत् मार्तण्डशब्दविषये। कैलिफोर्नियातः काचित् भगिनी प्रश्नं कृतवती आसीत्। आदित्यहृदयस्तोत्रे मार्ताण्डः इति नैकवारं प्रयुक्तमस्ति इति अस्ति, किन्तु परिशीलितं मयापि रामायणस्य मूलं रूपं यदस्ति तत्र तु हरिदश्वसहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्तण्ड अंशुमान् इति एकत्र प्रयोगः अस्ति। अन्यत्र नम उग्राय वीराय सारंगाय नमो नमः, नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। उभयत्रापि मार्तण्डाय इत्येव प्रयोगः कृतः दृश्यते। यदि कदाचित् अन्यत्र कुत्रचित् मुद्रिते पुस्तके मार्ताण्डाय तो मार्ताण्डशब्दः कदाचित् दृष्टः चेत् प्रामादिकः इति चिन्तनीयं। किमर्थमिति चेत् सामान्यतः वयं वाचस्पत्यं शब्दकल्पद्रुमं च परिशीलयामः। तस्मिन् विशिष्य कोशद्वयेपि मार्तण्डः इत्येव रूपं दर्शितमस्ति, किन्तु कर्णाटके वयं शब्दकल्पद्रुमः इति अपरमपि कोशं परिशीलयामः। सोपि अत्यन्तं प्रामाणिकः कोशः अस्ति। तत्रापि मार्तण्डशब्दः एव दर्शितः अस्ति। तथापि कोशकारः अन्ते लिखितवान् अस्ति, केषुचित् मन्त्रेषु मार्ताण्डः इति शब्दप्रयोगः अपि कृतः दृश्यते इति। सः छान्दसः प्रयोगः, वैदिकः प्रयोगः। छान्दसः प्रयोगः यः अस्ति, वैदिकः प्रयोगः यः अस्ति, सः लोके भवितुं नार्हति। अतः लोके वयं मार्तण्ड इति रूपमेव प्रयुञ्ज्महे चेत् उत्तमम् इति ग्रन्थकारस्य आशयः। तथा पश्यामश्चेत् तादृशाः केचन प्रयोगाः तत्र तत्र दृश्यन्ते। यथा रामायणेपि तत्र तत्र समापयित्वा, अनुगत्वा इत्यादि रूपाणि दृश्यन्ते। समाप्य, अनुगत्य इति यत्र वक्तव्यं तत्र तादृशाः प्रयोगाः दृश्यन्ते। किन्तु अस्माकं सम्प्रदाये ते प्रयोगाः आर्षाः प्रयोगाः, ऋषिभिः कृताः प्रयोगाः। अतः ते साधवः इत्येव परिगण्यन्ते। किन्तु आर्षः प्रयोगः तथा अस्ति इति कृत्वा अहं तथा प्रयोक्तुं नार्हामि, यतः अहं ऋषिः नास्मि। मया तु लौकिकं व्याकरणम् एतदेव अनुसर्तव्यम्। एतदेव मनसि विचिन्त्य चिन्तयामश्चेत् मया मार्तण्डः इत्येव प्रयोगः क्रियते चेदेव उत्तमम्।
प्रसंगवशात् एतत् सदृशम् अन्यं शब्दम् अहं स्मरामि, शुद्धिकौमुदी पुस्तके नास्ति। सः शब्दः अस्ति मार्कण्डेयशब्दः। मृकण्डुमहर्षेः पुत्रः मार्कण्डेयः, मृकण्डोः अपत्यं पुमान् मार्कण्डेयः, शिवभक्तः मार्कण्डेयः। किन्तु तस्य विषयेपि बहवः भाषासु मार्काण्डेयः इति प्रयोगं कुर्वन्ति, किन्तु तत्रापि शब्दः मार्कण्डेयः इत्येव स्मारयितुम् इच्छामि। भवतु अद्यतनपाठस्य आरम्भं कुर्मः। अद्य प्रथमः शब्दः अस्ति विश्वस्थमण्डली। विश्वस्थमण्डली, अनयोर्मध्ये विश्वस्थमण्डली इति द्वितीयः शब्दः यः अस्ति सः एव साधुः। किमर्थम् इति चेत् शुद्धिकौमुदीकारः लिखति ट्रस्ट इत्येतम् अर्थम् अवगमयितुं दाक्षिणात्यैः एतस्य शब्दस्य प्रयोगः क्रियते। प्रायः उत्तरभारते न्यासः इति शब्दस्य प्रयोगः क्रियते। संस्कृतभारत्याः केन्द्रीयन्यासः देहलीनगरे अस्ति। न्यासः इति शब्दस्य प्रयोगः क्रियते। तस्मिन् अर्थे प्रायः दक्षिणभारते विश्वस्थमण्डली इति शब्दस्य प्रयोगः क्रियते। तत्र विश्वस्थः इति शब्दः अस्ति। कः अर्थः? विश्वे यः भवति सः भवति विश्वस्थः। विश्वस्थः इति शब्दः उचितः एव, वयं सर्वेपि विश्वस्थाः एव, किन्तु सः विश्वस्थशब्दः अत्र न अभिप्रेतः। विश्वासार्हः इति अर्थः अभिप्रेतः अस्ति। विश्वसिति इत्यस्य क्तान्तं रूपं विश्वस्तः इत्येतत् रूपं प्रयोक्तव्यं, तद्भवति विश्वस्तः इति। अत्र तकारः अल्पप्राणः न तु महाप्राणः, तस्मात् महाप्राणोपेतं विश्वस्थः इति रूपम् अत्र न युज्यते। विश्वस्थः इति शब्दः दोषपूर्णः इति न वदामः, अर्थः भिन्नः भवति। इदानीं स्वर्गस्थाः सन्ति देवाः, वयं सर्वेपि भूलोकस्थाः स्मः, सर्वेपि वयं विश्वस्थाः एव स्मः, किन्तु कस्मिंश्चित् न्यासे मण्डली मध्ये विद्यमानाः तु वयं विश्वस्ताः भवामः। अतः अहं संस्कृतभारत्याः विश्वस्तः अस्मि इति वक्तुं शक्नोमि। तस्मिन् अर्थे तकारः अल्पप्राणः प्रयोक्तव्यः। अग्रिमः शब्दः अस्ति बभ्रुवाहनः। रूपद्वयं दर्शितमस्ति। प्रथमं बभ्रुवाहनः, अनन्तरमस्ति बभ्रुवाहनः। महाभारतकथायाम् एतन्नामकः अर्जुनपुत्रः कश्चिदस्ति। चित्राङ्गदायाः अर्जुनस्य च पुत्रः अस्ति बभ्रुवाहनः। अत्र शुद्धिकौमुदीकारः लिखति बभ्रुः नाम अग्निः। विष्णुः, शिवः, पिङ्गलवर्णोपेतः इत्यादयः अपि तस्य अर्थाः, बभ्रु शब्दस्य अर्थाः। बिभर्ति इति बभ्रुः। डु भृञ् धारणपोषणयोः इति धातुः, तस्य कुः इति प्रत्ययः। ऋकारेण सह स्थितः भकारः महाप्राणः। अल्पप्राणोपेतः असाधुः। अतः बभ्रुवाहनः इत्यत्रापि रेफेण सह स्थितः
भकारः महाप्राणः एव भवेत्। अतः वयं वदामः अर्जुनस्य पुत्रः बभ्रुवाहनः, न तु बभ्रुवाहनः। अग्रिमः शब्दः अस्ति दूर्वासः, दूर्वासाः, दुर्वासाः इति त्रीणि रूपाणि दर्शितानि सन्ति। एतेषु त्रिषु रूपेषु अन्ते उच्चारितं दुर्वासाः इति रूपं यदस्ति तदेव साधु। किमर्थम् इति चेत् दुर्वासाः इत्यत्र दुर् इति प्रादिः उपसर्गः, दुर् इति उपसर्गः। वासस् इत्येषः सकारान्तः शब्दः। वासः, वाससि, वासांसि इत्येवं रूपाणि भवन्ति। दुर् नाम निन्दितं वासः वस्त्रं यस्य सः इति। दुर्वासस्य वस्त्रं सर्वदापि निन्दितं भवति स्म, इत्युक्ते अत्यन्तं शुभ्रं स्वच्छं वस्त्रं भवति स्म इति नास्ति, अतः निन्दितं वस्त्रं भवति स्म इति वा। दुर्नाम दुष्टं निगूढं वासः इव धर्मावरणत्वं यस्य सः इति वा व्युत्पत्तिः। प्रकारद्वयेन व्युत्पत्तिः दर्शिता अस्ति। दुर्वासाः इत्यस्य एवं व्युत्पत्तिद्वयं दर्शितमस्ति। दकारोत्तरस्य उकारस्य न दीर्घः, दुर् इति उपसर्गः, दूर् इति न, अतः दीर्घः नास्ति। अतः दूर्वासाः इति रूपम् असाधु। अन्यच्च स च शब्दः सकारान्तः न तु अकारान्तः। अतः दुर्वासः, दुर् इति इत्यत्र तु ह्रस्वं स्वीकृतं, किन्तु दुर्वासः इति अकारान्तत्वं कुर्मः चेत् तत्रापि दोषः। अतः तु दुर्वासाः इत्येव प्रयोगः करणीयः। महर्षिः दुर्वासाः आगतः, दुर्वाससः कोपः आगतः, दूर्वाससः दूर्वासः इत्यादि प्रयोगाः न करणीयाः। अग्रिमः शब्दः अस्ति प्रसाधनं। प्रसादनम्। अहं केशप्रसाधनं करोमि इति प्रयोगं वयं कुर्मः तदा तदा, किन्तु प्रसादनं नाम अलङ्करणं, स्वच्छकरणं, सन्तोषणं वा। तत्र धातुः अस्ति विशरणाद्यर्थकः षदुल् धातुः। षदुल् विशरणगत्यवसाधनेषु इति धातुः अस्ति। अतः दकारः तत्र अल्पप्राणः, षद् इति दकारः अल्पप्राणः। अतः किं वक्तव्यं? प्रसादनम् इत्येव वक्तव्यं। किन्तु साधनम् इति शब्दः अस्ति खलु इति प्रश्नः भवति चेत् उपकरणाद्यर्थकं साधनम् इति रूपम् अस्ति एव, किन्तु तस्मिन् साधनशब्दे तु धकारः महाप्राणः। लेखितुं लेखनी मम एकं साधनम् अस्ति। तत्र संसिद्ध्यर्थकः साधधातुः। साधनम् इत्यत्र धातुः एव भिन्नः, प्रसादनम् इत्यत्र धातुः अन्यः भिन्नः। तत्र यत् साधनम् अस्ति, उपकरणं यदस्ति तदेव यदि अत्युत्तमम् अस्ति, प्रकृष्टं साधनं प्रसाधनम् इति प्रयोगः भवितुमर्हति, किन्तु अर्थः अन्यः। अहं केशप्रसादनं करोमि, अत्र तु धातुः अन्यः, अतः केशप्रसादनम् अथवा अन्यत् किमपि साधनं तो प्रसादनम्। एषः दकारः अल्पप्राणोपेतः। कार्यालयेषु लघुः कश्चन प्रकोष्ठः भवति,
प्रसादनगृहं प्रसादनप्रकोष्ठः सः भवितुमर्हति, प्रसाधनं न। अग्रिमः शब्दः अस्ति पृष्ठं पृष्ठं। प्रथमम् उच्चारितम् अल्पप्राणटकारोपेतम्, अनन्तरम् उच्चारितमस्ति महाप्राणठकारोपेतम्। अनयोर्मध्ये द्वितीयमेव शुद्धमस्ति। पत्रस्य अथवा कागदस्य भागः पुरोभागः पृष्ठभागः वा, पुरोभागः अस्ति पृष्ठभागः अस्ति, पुरोभागः पृष्ठभागः वा, शरीरस्य पूर्वार्धः पश्चार्धः वा, तथा प्रयोगः क्रियते। अत्र अभिप्रेतः पृष्ठशब्देन। तत्र च पृषधातोः सेचनार्थकः पृषधातुः, तस्य थक् प्रत्ययः निपातनात्। स्मारयितुमिच्छामि, प्रायः अस्माकं निकटे विद्यमाने शुद्धिकौमुदी पुस्तके अत्र यक् इति रूपं दृश्यते, किन्तु सः मुद्रणदोषः, थक् निपातनात् इति भवेत्, थक् इति प्रत्ययः। अतः महाप्राणः ठकारः एव प्रयोक्तव्यः। अल्पप्राणे प्रयुक्ते तु क्तप्रत्ययान्तता सिद्ध्येत्। पृषधातोः प्रच्छधातोः वा, पृषधातोः क्तप्रत्यये कृते सति पृष्ठः इति रूपं सिद्धं भवति। एवमेव प्रच्छनीप्सायां धातोः क्तप्रत्ययः कृतश्चेदपि पृष्ठः इति अल्पप्राणटकारोपेतं रूपं सिद्धं भवति। यथा भवता प्रश्नः पृष्ठः तद्रूपं भवितुमर्हति, किन्तु अत्र सः अर्थः न अभिप्रेतः, स च अत्र न अभिप्रेतः। कागदस्य पश्चार्धार्थे पुटशब्दोऽपि प्रयोक्तुं शक्यः। कागदमस्ति, कागदस्य पृष्ठे अहं लिखामि इति वक्तुं शक्नुमः। तो अत्र पञ्चपृष्ठानि सन्ति इति यद् वक्तव्यं, तस्मिन् स्थाने पञ्चपुटानि सन्ति, पुटशब्दस्यापि प्रयोगं कर्तुं शक्नोमि। अस्मिन् अर्थे पृष्ठशब्दः यः अस्ति सः महाप्राणठकारोपेतः एव। अग्रिमः शब्दः अस्ति कुष्ठः कुष्ठः। कुष्ठं नाम रोगविशेषः। स च शब्दः महाप्राणोपेतः। ठकारः महाप्राणः भवेत्। कृष्णाति अंगम् इत्यर्थे कृषधातोः क्थन् प्रत्ययः। अल्पप्राणयुक्तः टकारयुक्तः शब्दः असाधुः, अतः कुष्ठरोगपीडितः, सः कुष्ठरोगी अस्ति, तथा प्रयोगः करणीयः, न तु कुष्ठ इति। अग्रिमः शब्दः अस्ति वैढूर्यं। वैडूर्यं प्रथमं यद् उच्चारितमस्ति अत्र वैढूर्यं, ढकारः महाप्राणोपेतः अस्ति। द्वितीयवारम् उच्चारितं वैडूर्यं, डकारः अल्पप्राणोपेतः अस्ति। अत्र महाप्राणोपेतं वैढूर्यम् इति रूपम् असाधु। मणिविशेषः वैडूर्यपदेन निर्दिश्यते। कथाः वदामः। कश्चन महाराजः आसीत्, तस्य निकटे बहूनि रत्नानि मौक्तिकानि वैडूर्याणि च आसन्। वैढूर्यम् इति न वक्तव्यम्। विषकलितः। विषकलितः प्रथमः शब्दः अस्ति विषकलितः। षकारः मूर्धन्यः षकारः अस्ति।
द्वितीयवारं विषकलितः तालव्यः शकारः अस्ति। कस्मिन् अर्थे वयं प्रयुञ्ज्महे? सम्यक् विमृष्टः इत्यर्थे प्रयुज्यते एषः शब्दः। माघस्य प्रयोगो यथा इति विषकलितार्थाम् औद्धवीं वाचमेनाम् इति प्रयोगः कृतः अस्ति। उद्धवः किञ्चित् वचनं वदति। उद्धवस्य वाक् कीदृशी अस्ति? औद्धवी वाक् कीदृशी अस्ति इति चेत् विषकलितार्था अस्ति, सम्यक् विमृष्टार्था अस्ति। एतस्मिन् अर्थे प्रयोगः क्रियते। वयमपि कदाचित् किञ्चित् भिन्नार्थे प्रयोगं कुर्मः। एकं शब्दं लिखामः, तस्मिन् शब्दे 5 अक्षराणि सन्ति इति चिन्तयन्तु। स्पष्टतया मया न दृश्यते, अक्षराणि विषकलिततया लिखतु इति वदामः। सपरेट् सपरेट् इत्यर्थे तात्पर्यार्थः समानः, विषकलितम् इत्येव। अत्र शकारः तालव्यः शकारः विषकलितः इति। मूर्धन्ये शकारे प्रयुक्ते तु विषकलितम् इति रूपं भवति। तस्य अर्थस्तु विषकलितं नाम विषसहितं विषयुक्तम् इति अर्थस्य सिद्धिः भवति, किन्तु सः अर्थः अत्र न अभिप्रेतः। अतः वयं सामान्यव्यवहारे वयं वर्णान् विषकलितरूपेण लिखामः, एतादृशान् प्रयोगान् कुर्मः। अग्रिमः शब्दः अस्ति याञ्चा याज्ञा। प्रथमशब्दे याञ्चा ञकारस्य उच्चारणं प्रथमं कृतमस्ति, चकारस्य उच्चारणम् अनन्तरं कृतमस्ति। द्वितीयवारं यद् उच्चारितं तत्र याज्ञा, चकारस्य उच्चारः आदौ कृतः अस्ति, तथैव ञकारस्य उच्चारः अनन्तरं कृतः अस्ति। अनयोर्मध्ये द्वितीयं रूपमेव साधु। शुद्धिकौमुदीकारः लिखति याञ्चा इति प्रयोगः असाधुः। याचनार्थकता अत्र। याचिर्धातोः नङ् प्रत्ययः, प्रत्ययः परः एव, अनन्तरमेव प्रत्ययः आयाति। यदि प्रत्ययः मित् अभविष्यत् तर्हि याञ्चा इति रूपं सिद्धं स्यात्, तथा तु नास्ति। अतः याचिन्या इत्येव प्रयोक्तव्यं। चकारः आदौ ञकारः अनन्तरम् इति अर्थः। वयं कालिदासस्य प्रयोगमपि स्मर्तुं शक्नुमः। सः वदति याज्ञा मोघा वरमधिगुणे नाधमे लब्धकामा इति मेघदूते लिखति। सः यक्षः मेघम् उद्दिश्य मम प्रियां प्रति सन्देशं प्रेषयतु इति प्रार्थनां करोमि इति चिन्तयति। सः वदति महापुरुषाणां समीपे याचनां कृत्वा सा याचना व्यर्था भवति चेदपि तदेव वरम्। अधमानां पुरतः याचनां कृत्वा फलसिद्धिः भवति चेदपि तत् न उत्तमम्। अतः सः वदति याज्ञा मोघा वरमधिगुणे नाधमे लब्धकामा। अग्रिमः शब्दः अस्ति विष्टा विष्ठा। प्रथमशब्दे टकारः अल्पप्राणोपेतः विष्टा इति। द्वितीयः शब्दः विष्ठा,
अत्र ठकारः महाप्राणः अस्ति विष्ठा। अनयोर्मध्ये द्वितीयं रूपं विष्ठा इत्येतदेव शुद्धम्। मलार्थकः अस्ति विष्ठा शब्दः। तथा हि अमरः गूथं पुरीशं वर्चस्कम् अस्त्री विष्ठा विषौ स्त्रियौ इति। वितिष्ठते उदरे इति विष्ठा। वि इति उपसर्गः ष्ठा गति निवृत्तौ इति धातुः ततः क प्रत्ययः। अतः शकारोत्तरं महाप्राणः ठकारः प्रयोक्तव्यः। धातुरेव ष्ठा धातुः अस्ति, अतः ठकारः महाप्राणः एव प्रयोक्तव्यः, न तु टकारः अल्पप्राणः। पंचतंत्र कथादिषु एतस्य प्रयोगः बहुधा कृतः दृश्यते। कश्चित् पक्षी विष्ठाम् अकरोत्, एवं प्रयोगः तत्र दृश्यते। अग्रिमः शब्दः अस्ति लोष्ठं लोष्टम्। प्रथमशब्दः अस्ति महाप्राणठकारोपेतः शब्दः लोष्ठम् इति। द्वितीयमस्ति लोष्टम् अल्पप्राणटकारोपेतः शब्दः। अत्र शकारोत्तरः टवर्गप्रथमः लोष्टम् इत्यत्र, न तु टवर्गद्वितीयः ठकारः लोष्ठम् इति न। संघातार्थकः लोष्टधातुः अत्र, अतः महाप्राणयुक्तः प्रयोगः दोषाय एव। लोष्ठम् इति प्रयोगः दोषाय एव। कोशो यथा लोष्टानि लोष्टयः पुंसि इति अमरकोशे दर्शितमस्ति। पंचतंत्रस्य प्रयोगं स्मरामि। मातृवत् परदारेषु परद्रव्येषु लोष्टवत्। धर्मबुद्धयः कथं चिन्तयन्ति इति चेत् परद्रव्येषु लोष्टवत् चिन्तनं कुर्वन्ति। लोष्ठ इति प्रयोगः न लोष्टवत्। अग्रिमः शब्दः अस्ति मंदोदरी मंडोदरी। मया अन्यथा उच्चारणं कृतं। प्रथमं तु मंडोदरी इति दर्शितमस्ति, अनन्तरं मंदोदरी इति पुस्तके अस्ति। अनयोर्मध्ये इदानीं द्वितीयवारं यदुच्चारितं मंदोदरी इति रूपमेव शुद्धम्। मंदम् उदरं यस्याः सा मंदोदरी। मयसुता रावणमहिषी सा रामायणकथायां मंदोदरी रावणं हितवचनानि वदति, वयं दृष्टवन्तः एव स्याम। अत्र मंदोदरी इत्यत्र डकारश्रवणं नास्ति। प्रादेशिकभाषायां श्रूयते। प्रादेशिकभाषासु सर्वत्रापि रावणस्य पत्नी मंडोदरी, किन्तु रावणस्य पत्नी तु अस्ति मंदोदरी, दकारोपेतं रूपम्। नात्र मंडशब्दस्य सम्बन्धः कोऽपि। तस्मात् कारणात् मंदोदरी इत्येव प्रयोगः करणीयः। अस्मिन् प्रकरणे अन्तिमः शब्दः अस्ति कोष्टकं कोष्ठकं। कोष्टकं कोष्ठकं। कृशनिष्कर्षे धातोः उणादौ थन् प्रत्यये कोष्ठः इति रूपम्। प्रकोष्ठ धान्यागारादयः अर्थाः तस्य। अल्पः कोष्ठः कोष्ठकम्। प्रत्ययः तु थन्, तस्य ष्टुत्वात् ठकारः। अल्पप्राणोपेतं टकारोपेतं रूपं नास्ति।
संस्कृतभारत्याः कार्यकर्तारः वयं क्रियापदकोष्ठकस्य उपयोगं कुर्मः। सर्वेपि कोष्ठकं गृह्णन्तु, कोष्ठकम् उद्घाटयतु, कोष्ठकं गृहीत्वा पाठयामि इति प्रयोगः अस्माभिः न करणीयः। कोष्ठकम् इति शब्दः। एतावत् लिखित्वा द्वितीयम् अध्यायं समाप्य इव न समापयति, तथापि शुद्धिकौमुदीकारः लिखति, एतादृशाः दोषाः प्रायः अनन्ताः। शृङ्गग्राहिकया कानिचित् उदाहरणानि अत्र दर्शितानि। शृङ्गग्राहिका, उपरि शृङ्गं भवति, एवम् आपाततः ग्रहणेन शृङ्गं तु प्राप्यते, द्वित्राणि ग्रहीतुं शक्नुमः। एवं शृङ्गग्राहिकतया कानिचित् उदाहरणानि अत्र दर्शितानि सन्ति। एतादृशानां दोषाणां निवारणस्य एकः एव परिहारः अवधानदानम् इति। अतः अस्माभिः सर्वैः सर्वदा अवधानं दातव्यम्। बोधनीयं, विस्तरेण वक्तव्यं वा न किञ्चिदस्ति। अतः अवधानं दीयताम् इति एतावदेव वदामः एतद्विषये। अतः अवधानं दीयतामिति अहं ग्रन्थकारस्य वचनमेव पुनरुच्चारयामि। ततः अग्रे अस्ति लिङ्गविषये, पुस्तके लिखितमस्ति लिङ्गम्। संस्कृतभाषायां लिङ्गव्यवस्था अतिविलक्षणा। कः शब्दः किं लिङ्गकः इति ज्ञातुं न शक्यते अल्पेन प्रयासेन। पर्यायपदानि अपि समानलिङ्गकानि न भवन्ति क्वचित्। उदाहरणं दर्शयति, शब्दः पुंसि, तदर्थकमेव पदं नपुंसके। कर्णः पुंसि, तदर्थकं श्रोत्रं नपुंसके। शरीरं नपुंसके, तदर्थकः कायः पुंसि। एकस्मिन्नेव अवयविनि स्थिताः अवयवाः विभिन्नलिङ्गकाः। यथा मुखं, कर्णः, नेत्रं, नासिका, जिह्वा, दन्तः, श्मश्रु इत्येवं भिन्नभिन्नशब्दाः भवन्ति। अतः तत्रत्याः नासिका जिह्वादयः स्त्रियाम्, उदरनेत्रादयः नपुंसके। अतः एव पंडिताः अपि लिङ्गविषये मुह्यन्ति बहुधा। काव्याध्ययनं, कोशपरिशीलनम्, अभियुक्तानां भाषणस्य सश्रद्धं श्रवणम् इत्यादयः अंशाः लिङ्गज्ञानं वर्धयन्ति। काव्याध्ययनम् इत्युक्तमस्ति, यानि कानिचित् काव्यानि अस्माभिः पुनः पुनः अध्येतव्यानि। काव्येषु कथं प्रयोगः कृतः अस्ति इति परिशीलयामः चेत् अस्माकं लिङ्गविषयकं ज्ञानं वर्धते। द्वितीयमस्ति कोशपरिशीलनम्। येषु दिनेषु सर्वेषां हस्तेपि कोशाः भवन्ति। इदानीम् अस्माकं दूरभाषायन्त्रेपि वाचस्पत्यं वा शब्दकल्पद्रुमं वा वयं सुखेन रक्षितुं शक्नुमः। यदि सः कोशः अस्ति, झटिति संशये आगते सति झटिति अस्माभिः उद्घाट्य दर्शनीयं, द्रष्टव्यम्। एतस्य शब्दस्य लिङ्गं किम् इति अस्माभिः परिशीलनीयम्। अतः पुनः पुनः कोशपरिशीलनेन अस्माकं शब्दानां लिङ्गविषयकं ज्ञानम् अधिकं भवति, वर्धते। तृतीयमस्ति अभियुक्तानां भाषणस्य
सश्रद्धं श्रवणम्। ये च विद्वांसः सन्ति, भाषायाम् अत्यन्तं प्रगल्भाः सन्ति, समर्थाः सन्ति, तेषां भाषणं वयं सश्रद्धं शृणुमः। तैः कश्शब्दः कस्मिन् लिङ्गे प्रयुक्तः अस्ति तस्य परिशीलनं कुर्मः चेत् अस्माकं लिङ्गविषयकं ज्ञानं वर्धते एव। इत्यादयः अंशाः लिङ्गज्ञानं वर्धयन्ति। ये व्याकरणं पठितवन्तः ते प्रत्ययं दृष्ट्वा अपि लिङ्गं मोहन्ते। ये वैयाकरणाः सन्ति, सम्यक् व्याकरणम् अधीतवन्तः सन्ति, ते शब्दं दृष्ट्वा तत्र कः प्रत्ययः इति ज्ञात्वा अनुक्षणं लिङ्गं किमिति वक्तुमर्हन्ति। तेषां तद् सामर्थ्यं भवति। किमर्थम् इति चेत् घञन्ताः पुंसि, घञ् प्रत्ययः अस्ति चेत् घञन्तः शब्दः पुल्लिङ्गे एव भवति। घञन्ताः पुंसि, क्तिन्नन्ताः स्त्रियां, क्तिन् प्रत्ययान्तः अस्ति चेत् कृतिः, तादृशाः शब्दाः सन्ति चेत् ते सर्वेपि स्त्रियां भवन्ति। लुडन्तः नपुंसके भवन्ति। करणं, वदनं, हसनम् इत्यादयः लुडन्ताः शब्दाः नपुंसके इत्येवं ते लिङ्गं जानीयुः। तत्र प्रत्ययभागः सुस्पष्टः, तत्र एतत् शक्यं। किन्तु अस्मदादीनां का गतिः? वयं कः प्रत्ययः इत्येव न जानीमः चेत् अस्माकं तु पूर्वोक्ताः एव मार्गाः, कोशपरिशीलनं, काव्यानां परिशीलनम् अथवा अभियुक्तानां भाषणस्य सश्रद्धं श्रवणम्। सो इतरत्र तु तेषामपि कष्टम् अस्त्येव। सर्वत्रापि प्रत्ययं दृष्ट्वा वक्तुं न शक्यते, कुत्रचित् शक्यते इति शुद्धिकौमुदीकारः लिखति। इदानीं तद्विषये सः एकस्य प्रकरणस्य आरम्भं करोति। अहं केवलम् एकम् उदाहरणं दर्शयित्वा अद्यतनपाठं समापयामि। केचन शब्दाः नियतलिङ्गाः भवन्ति। विशेष्यनिघ्नानामिव येषां लिङ्गं न परिवर्तते ते उच्यन्ते नियतलिङ्गाः। इत्युक्ते केषाञ्चित् शब्दानां लिङ्गं निश्चितमस्ति, तद् कदापि न परिवर्तते। किन्तु केचन विशेष्यनिघ्नाः शब्दाः सन्ति। विशेष्यनिघ्न इत्यस्य अर्थं दर्शयति। निहन्यते नाम आश्रीयते इति निघ्नः, आश्रितः इत्यर्थः। विशेष्यस्य निघ्नः, विशेष्यनिघ्नः, विशेष्याधीनः इति तात्पर्यम्। उदाहरणं वदामि। उत्तम इति कश्चन शब्दः अस्ति। बालकः इति वदामि चेत् उत्तमः बालकः। बालिका इति वदामि चेत् उत्तमा बालिका। पुस्तकम् इति वदामि चेत् उत्तमं पुस्तकम्। अत्र उत्तमशब्दस्य लिङ्गं यदस्ति तद् अग्रे यद् विशेष्यम् उच्यते तदधीनमस्ति। तत्र पुल्लिङ्गं यदि प्रयुज्यते अत्रापि पुल्लिङ्गं भवति। अतः विशेष्यनिघ्नान् शब्दान् विहाय अन्ये केचन शब्दाः नियतलिङ्गाः सन्ति। तेषां केषाञ्चित् सङ्ग्रहः अत्र कृतः दृश्यते। यथा प्रथमम् उदाहरणं दर्शयति। मित्रम्। वयम् एतस्य शब्दस्य प्रयोगं बहुधा कुर्मः, बहुवारं कुर्मः। उदाहरणवाक्यं दर्शितमस्ति। रमेशः मम मित्रम्। रमेशः इत्युक्तवान् अस्मि, तर्हि मित्रः इति वक्तव्यं वा इति कदाचित् सामान्यानाम् अस्मादृशानां संशयः भवितुम् अर्हति। अत्र रमेशः पुंसि, मित्रशब्दश्च नपुंसके। रमेशः मम मित्रम्। तर्हि रमेशः मित्रः इति न वक्तव्यं वा? मित्रः इति शब्दः नास्ति वा इति पृच्छन्ति चेत् पुल्लिङ्गवाची अपि कश्चन मित्रशब्दः अस्ति, किन्तु सः
सूर्यं बोधयति। सूर्यनमस्कारं यदा कुर्मः प्रथममेव ॐ मित्राय नमः इति वदामः। मित्रः नाम सूर्यः। स च शब्दः पुल्लिङ्गः शब्दः, मित्रः इति शब्दः, किन्तु सः शब्दः सूर्यं बोधयति। सुहृत्पर्यायः मित्रशब्दः तु नपुंसके एव। स च नियतलिङ्गः। नियतलिङ्गाः यत्र प्रयुज्यन्ते तत्र यल्लिङ्गं यद्वचनं या च विभक्तिर्विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिर्विशेषणस्यापि इत्येतस्य नियमः अन्वितः न भवति। अतः रमेश शब्दः पुंसि चेदपि मित्रशब्दः नपुंसके एव स्यात्। अतः एव रमेशः मम मित्रम् इत्येव प्रयोगः करणीयः। तथा हि कोशः मित्रं सुहृदि न द्वयोः इति मेदिनीकोशः अस्ति। कदाचित् काश्चन भगिन्यः पृच्छेयुः, तर्हि एषा काचिदस्ति, रमा अस्ति, किं वक्तव्यं? रमा अपि मम मित्रम् एव। इतोपि स्पष्टीकर्तुम् इच्छति चेत् रमा मम सखी इति प्रयोगः क्रियताम्। मित्रशब्दस्य प्रयोगं करोति चेत् सुहृद्वाचकत्वम् अस्ति चेत् रमा मम मित्रम् इत्येव प्रयोगः करणीयः। एतावदुक्त्वा अद्यतनपाठं समापयामि। नमो नमः।